तस्य भावस्य प्रकटनम अस्माभिः विधातुं न शक्यते। एतदर्थं वाक्यनिर्माणम् अस्माभिः विधीयते। किंच सर्वोऽपि जनः वाक्येनैव स्वीयम् अभिप्रायम् अन्यं प्रति प्रेषयति, अन्यस्य च भावं वाक्येनैव अधिगच्छति। तर्हि वाक्यनिर्माणम् अत्यन्तम् आवश्यकम्। अत एव वैयाकरणाः वाक्ये एव शक्तिम् अङ्गीकुर्वन्ति। तर्हि वाक्यं किं भवति, वाक्यस्य स्वरूपं किमस्ति इति यदि वयं विचारयामश्चेत् तदानीम् अमरकोशकारेण सुप्तिङन्तचयो वाक्यम् इति तत्र वाक्यस्य लक्षणं निगदितमस्ति। तर्हि वाक्यमित्युक्ते सुपां समुदायः नाम सुबन्तानां समुदायः, तिगन्तानां समुदायः, सुबन्त तिगन्तयो वा समुदायः वाक्यम् अभिधीयते। तर्हि तत्र वाक्ये बहूनि पदानि समापतन्ति। एकस्मिन् वाक्ये बहूनि पदानि समापतन्ति। तत्र प्रति पदं काचित् विभक्तिः अस्माभिः अवश्यं श्रूयते। एकं वाक्यं भवति, वाक्ये पदानि भवन्ति, प्रतिपदं च या काचित् विभक्तिः अस्माभिः अवलोक्यते। तर्हि तत्र विभक्ति या अस्ति सा विभक्तिः कारकत्वेन अस्माभिः व्यवह्रियते इति अत्र वक्तुं शक्यते। तर्हि कारकं यावत् कश्चित् न वेत्ति तावत् पर्यन्तं तत्र विभक्तिं विधातुं न पारयति इति। तर्हि इदानीं वयं किञ्चित् विचारयामः। तत्र श्रीमता भट्टोजी दीक्षितेन सिद्धान्तकौमुद्यां कारकप्रकरणं निरूपितमस्ति। तर्हि कदाचित् भवन्तः अस्मिन् विषये विचारितवन्तः यत् लघु सिद्धांत कौमुद्यां भट्टोजी दीक्षितस्य शिष्येण श्रीमता वरदराजाचार्येण विभक्त्यर्थ प्रकरणम् इति नामकरणं कृतमस्ति। श्रीमता भट्टोजी दीक्षितेन तु कारक प्रकरणम् इति नामकरणं कृतमस्ति। इतोपि उद्ग्रन्थं प्रति यद्वयं गच्छामः, यथा भूषणसारः, सिद्धान्तमञ्जूषः, तर्हि तत्र सुबर्थ प्रकरणम् इति नामकरणं दृश्यते। तर्हि इदानीं भवतां मनसि संशयः जायेत यत् एकस्यैव प्रकरणस्य भिन्नानि भिन्नानि नामानि अस्माभिः लक्ष्यन्ते। तर्हि तथा किमर्थम् अस्माभिः लक्ष्यते? क्वचित् विभक्त्यर्थ प्रकरणं, क्वचित् कारक प्रकरणं, क्वचित् सुबर्थ प्रकरणं। तत्र किम् औचित्यम् इति एकवारं वयं पश्यामः। किन्नाम उचितमस्ति इति एकवारम् अत्र चर्चां कुर्मः। तर्हि स्वाभाविकः खलु अयं प्रश्नः कदाचित् प्रतियोगी परीक्षासु अथवा साक्षात्कारादिषु एतादृशः प्रश्नः तत्र पृच्छकैः अवश्यं क्रियते एव। तर्हि तत्र एवं वक्तव्यं भवति, औचित्यं कुत्र अस्ति? कारक प्रकरणम् इति नामकरणे औचित्यम् अथवा विभक्त्यर्थ प्रकरणे इति नामकरणे औचित्यम् आहोस्वित्, सुबर्थ प्रकरणम् इति नामकरणे औचित्यम्। तर्हि विभक्त्यर्थ प्रकरणम् इत्यपि कर्तुं शक्यते, कारक प्रकरणम् इत्यपि कर्तुं शक्यते, सुबर्थ प्रकरणम् इत्यपि कर्तुं शक्यते। इदानीं प्रश्नः जागर्ति, कारक प्रकरणम् इत्युक्ते तत्र किं भवति कारकम्? तर्हि कारकम् इत्युक्ते क्रियाजनकं कारकम्
इति कारकस्य स्वरूपं विद्यते। तर्हि कारक प्रकरणे षष्ठी विभक्ति अपि श्रूयते, उपपद विभक्ति अपि श्रूयते। तर्हि उपपद विभक्तिषु एवं च षष्ठी संबंध विभक्तिषु कारकत्वं नास्ति। नाम कारकत्व प्रकरणे उपपद विभक्तीनां संबंध विभक्तीनां कारकत्वं नास्ति। तर्हि कारकत्वं तत्र अव्याप्तम् एवं च तत्र संबंध विभक्तौ एवं च उपपद विभक्तौ कारकं यन्नाम वर्तते तन्नाम्नः अव्याप्तिः अस्ति। तस्मात् तस्मिन् प्रकरणे यावन्ता पदार्थाः निरूपिताः तत्र सर्वत्रापि कारकत्वं गच्छेत् किन्तु न गच्छति इति कृत्वा कारक प्रकरणम् इति नामकरणम् उचितं नास्ति इति प्रतीयते। तथापि अध्ययन काले गुरवः प्रतिपादयन्ति स्म यदत्र बाहुल्येन व्यपदेशाः भवन्ति इति व्युत्पत्ति बलात् अथवा इति नियम बलात् श्रीमता भट्टोजी दीक्षितेन कारक प्रकरणम् इति नामकरणं कृतमस्ति। नाम यथा कस्मिंश्चित् ग्रामे बहवः मल्लाः वसन्ति, अतः तस्य ग्रामस्य कीदृशः व्यवहारः अस्माभिः विधीयते, मल्लग्रामः इति। यस्मिन् ग्रामे बहवः गायकाः भवन्ति तर्हि तस्य ग्रामस्य कृते अस्माभिः व्यवहारः कथं क्रियते, गायकग्रामाः इति। एवमेव कस्मिंश्चित् ग्रामे बहवः सैनिकाः भवन्ति तदानीं वयं वदामः सैनिकग्रामः इति। इदानीं पश्यन्तु, एते ये व्यवहाराः सन्ति, सैनिकग्रामाः, मल्लग्रामाः एवं च शिक्षकग्रामाः, तर्हि तस्मिन् ग्रामे किं सर्वेपि शिक्षकाः भवन्ति, किं सर्वेपि मल्लाः भवन्ति वा, न भवन्ति। बाहुल्येन तेषां तत्र प्रतीतिः अस्ति इति कृत्वा मल्लग्रामाः इति लोके व्यवहारो जायते। तद्वदेव अत्र कारक प्रकरणेपि षष्ठी विभक्तेः उपपद विभक्तेः कारकत्वाभावेपि तत्र कारकस्य बाहुल्यात् श्रीमता भट्टोजी दीक्षितेन कारक प्रकरणम् इति नामकरणं कृतमस्ति। तदुपरि तच्छिष्येण वरदराजाचार्येण तु स्वगुरोः तत्र मार्गः न अनुश्रितः, अपि तु विभक्त्यर्थ प्रकरणं नामकरणं कृतमस्ति। तस्य वरदराजाचार्यस्य मनसि कदाचित् अयमेव विचारः समुत्पन्नः स्यात् यत् संबंधादिषु कारकत्वं न प्रसज्यते इति कृत्वा अस्माभिः तथा नामकरणम् एतस्य प्रकरणस्य करणीयं यत्र सर्वत्रापि नामकरणम् अन्वर्थतां गच्छेत् इति। अतः विभक्तीनाम् अर्थः यस्मिन् प्रकरणे प्रतिपाद्यते तत् प्रकरणं विभक्त्यर्थ प्रकरणं भवति। किन्तु विचारयन्तु भवन्तः, ये अत्र वैयाकरणाः अत्र विराजन्ते ते एकवारं चिन्तयन्तु, किं विभक्त्यर्थ प्रकरणं यन्नामकरणं कृतमस्ति तत् किम् उचितमस्ति? यतोहि विभक्तयः तिस्रः अस्माभिः परिलक्ष्यन्ते। सुविभक्तिः, तिङ् विभक्तिः, प्राग्दिशो विभक्तिः इति व्याकरणशास्त्रे विभक्तयः सन्ति। एवं किल? सुविभक्तयः, तिङ् विभक्तयः, प्राग्दिशो विभक्ति इति सूत्र अधिकारे अपि विभक्तयः सन्ति। तर्हि किम् अत्र विभक्त्यर्थ प्रकरणे वरदराजाचार्येण केवलं सुपविभक्तीनामेव अर्थः प्रतिपाद्यते, न तु तिङां नैव खलु प्राग्दिशो विभक्तीनां। तर्हि
इदानीं यन्नामकरणमस्ति तदपि नामकरणम् अव्याप्तं। कुत्र अव्याप्तम् इति चेत् तिगन्त विभक्ति या अस्ति, यतोहि तिगन्तस्यापि विभक्ति संज्ञा व्याकरणशास्त्रे कृता अस्ति। अतः विभक्तिपदेन तिगन्तस्यापि ग्रहणं भवति, विभक्तिपदेन प्राग्दिशो विभक्तेः इत्यधिकारे पठितानां विभक्तीनामपि तत्र ग्रहणं भवत्येव। तस्मात् कथं तत्र विभक्त्यर्थ प्रकरणं गमिष्यति गच्छेत् किल इति चेत् तत्र अस्माकं गुरवः प्रतिपादयन्ति स्म। विभक्त्यर्थ प्रकरणम् इति नाम यद्वर्तते तत् नाम तत्रापि गच्छत्येव। तिगन्त रूपाया विभक्तिः तद्विभक्तेः अपि अत्र विभक्त्या ग्रहणं भवत्येव। कथं भवति इति चेत् तिङ् समानाधिकरणे प्रथमा, तत्र विभक्त्यर्थ प्रकरणे तिङ् समानाधिकरणे प्रथमा इति वार्तिकं श्रूयते। कः अभिप्रायः एतस्य वार्तिकस्य इति चेत् तिङ् वाच्यं यत्कारकं भवति तत्कारकेण सह यस्य समानाधिकरण्यं भवति तत्र प्रथमा विभक्तिः भवति। यथा देवदत्तः पचति इत्यस्ति, तर्हि अत्र पचति इत्युक्ते तिगन्तं। तर्हि तत्र यः यत् आख्यातवाच्यं कर्तृत्वं तेन कर्त्रा समं देवदत्तस्य समानाधिकरण्यं वर्तते इति कृत्वा तादृशः अर्थः अपि तत्र विभक्त्यर्थ प्रकरणे प्रतिपाद्यते इति कृत्वा तस्यापि निरूपणम् अत्र भवति। तस्मात् विभक्त्यर्थ प्रकरणं यन्नामकरणं कृतमस्ति तेन नामकरणेन तस्य तिगन्त विभक्तेरपि ग्रहणं भवत्येव, नाम तदर्थस्यापि निरूपणम् अत्र क्रियते। तर्हि प्राग्दिशो विभक्ति प्रकरणे ये याः विभक्तयः सन्ति तेषामत्र कथं ग्रहणं तदा तत्र गुरवः कथयन्ति स्म। तस्यापि तत्र ग्रहणं भविष्यत्येव, तदर्थस्यापि अस्मिन् प्रकरणे निरूपणं विधीयते। कथम् इति चेत् तत्र पंचम्याः तसिल् इति तसिल् प्रत्ययः यत्र भवति तस्य विभक्ति व्यवहारः अस्ति। तर्हि पंचमी विभक्तेः अत्र निरूपणात् तदर्थस्य स्मरणात्, नाम पंचम्याः तसिल् इति सूत्रेण विहितस्य तसिल् प्रत्यान्तस्य अत्र कारक प्रकरणे स्मरणात् तदर्थस्यापि अत्र निरूपणं क्रियते इति कृत्वा विभक्त्यर्थ प्रकरणम् इति यन्नामकरणमस्ति तत् समीचीनमेव इति गुरवः प्रतिपादयन्ति स्म। सुबर्थ प्रकरणम् इति नामकरणे तु न कश्चन क्लेशः, एतादृशस्य व्याख्यानस्य तत्र अवसरः नास्ति। अव्याप्तिः अतिव्याप्तिः एवं च असम्भवरूपादिदोषैः सुबर्थ प्रकरणं ग्रस्तं न भवति, यतोहि तत्र एतादृशस्य व्याख्यानस्य अपेक्षा नास्ति इति कृत्वा सुपाम् अर्थः यत्र प्रकरणे निरूप्यते तत् प्रकरणं सुबर्थ प्रकरणं भवति। अतएव मंजूषायां भूषणसारे च सुबर्थ प्रकरणम् एव अस्ति। अस्तु, अयं विचारः सम्पन्नः। इदानीं कारकस्य प्रकरणस्य श्रीमता भट्टोजि दीक्षितेन तत्र सिद्धान्तकौमुद्यां निरूपितमस्ति। तर्हि का वा आवश्यकता अस्य प्रकरणस्य? यतोहि षडलिङ् प्रकरणे अस्माभिः तत्र विभक्तीनाम् अर्थः सामान्येन ज्ञातः। द्वेकयोर्द्वैचनैकवचने बहुषु बहुवचनम् इत्यादि सूत्रैः तत्र विभक्तेः एकत्वं द्वित्वं बहुत्वम् इत्यर्थः अस्माभिः ज्ञातः एव। तर्हि पुनः एतस्य प्रकरणस्य आरम्भः कस्मात् विधीयते?
इति प्रश्नस्य अयं समाधि भवितुमर्हति यत् तत्र सामान्येन विभक्तीनाम् अर्थः अजन्त पुल्लिंग प्रकरणे निरूपितः विशेषार्थं वक्तुम् एतस्य प्रकरणस्य आरम्भः। अतएव तत्र टीकादिषु लिख्यते तत्र सामान्यार्थं निरूप्य इदानीं विशेषान् अर्थान् नाम कर्तृत्व कर्मत्वादीन् अर्थान् इदानीम् अस्मिन् प्रकरणे विधास्यति इति कृत्वा कारकस्य अत्र निरूपणं विधीयते। तर्हि सर्वादौ अस्माकं मनसि अयं प्रश्नः उदेति यत् किं नाम कारकम् इति। तर्हि इदानीं क्रमेण वयं गच्छामः। कारकस्य बहूनि लक्षणानि तत्तत् टीका ग्रन्थेषु दृश्यन्ते, यथा क्रियाजनकं कारकं, क्रिया निर्वर्तकं कारकं, क्रिया निमित्तकं कारकं, क्रियान्वयी कारकम्। एवं रीत्या कारक विषयकाः बहवः पक्षाः दृश्यन्ते। क्रियान्वयी कारकम् इति दीक्षितमतं, क्रियाजनकं कारकम् इति नागेशमतं, क्रियानिमित्तकं कारकम् इति काशिकाकृन्मतं, क्रियानिर्वर्तकं कारकम् इत्यपि भाष्ये तत्र कारके इत्यस्मिन् सूत्रे दृश्यते। तर्हि इदानीं क्रियाजनकं कारकम् इत्येव अस्माकं सिद्धान्तभूता पक्षः। क्रियान्वयी कारकम् इति यद्दीक्षितेन अङ्गीकृतमस्ति तत्र नागोजी भट्टेन दोषाः दर्शिताः। अतः क्रियान्वयी कारकम् इति पक्षः अस्माभिः नाङ्गीक्रियते। क्रियान्वयी कारकम् इत्यस्मिन् पक्षे कीदृशः दोषः अस्ति इति अग्रे अस्माभिः निरूपयिष्यते। तर्हि आदौ कारकम् इत्यस्य कः अर्थः? भगवता भाष्यकारेण कथं क्रियाजनकत्वं कारकत्वं नाम क्रियाजनकं कारकं तत्र क्रियाजनकस्य लाभः कथं भवति? यतोहि यदा कदापि वयं कारकम् इति ब्रूमः तदानीं क्रियाजनकं कारकम् इत्येव अस्माभिः प्रतिपाद्यते। किन्तु विचारयन्तु भवन्तः, यदा पचति इति वयं वदामः, यदा पाचकः इति वयं कथयामः तदानीं तस्य कीदृशः विग्रहः अस्माभिः क्रियते? पचति इति पाचकः। पाठकः इति वयं यदा ब्रूमः तदानीं कथं भूतं विग्रहं दर्शयामः? पठति इति पाठकः। लेखकः इति यदा वयं ब्रूमहे तदानीं कथं भूतं विग्रहं प्रतिपादयामः? पठति इति पाठकः। तथैव प्रकृतेपि करोति इति कारकम् इत्येव खलु वक्तव्यं। तत्र क्रियापदस्य सन्निवेशः कस्मात् कारणात् भवति, क्रियायाः तत्र उपस्थितिः कथं भवति इति सर्वं भगवता भाष्यकारेण भाष्ये निरूपितमस्ति। तदेव अत्र मया किञ्चित् विलिख्य प्रतिपाद्यते। करोति निवर्तनार्थकः इति भाष्यकारः कथयति। निवर्तनार्थकः नाम उत्पादनार्थकः इत्यर्थः। एवं च नाम क्रियापदार्थस्य प्रकृते कथं लाभः? करोति कारकम् इत्येव अस्माभिः कथ्यते, किन्तु किं करोति इति प्रश्ने क्रियां करोति इत्युत्तरं भगवता भाष्यकारेण दत्तं। तर्हि क्रियायाः उपस्थितिः तत्र कथं तदा तत्र प्रतिपादयति। करोति नाम तत्र कारक घटकया क्रि धातु वर्तते, सः धातु निवर्तनार्थकः संपादनार्थकः इत्यर्थकः। एवं च क्रियायाः एव शब्देन साध्यत्व प्रतीतेः निवर्तनार्थके कारक शब्दे। तर्हि अत्र कः अभिप्रायः? क्रिया शब्देनैव साध्यत्व प्रतीतिः। साध्यत्वं नाम क्रियान्तराकांक्षा अनुत्थापकतावच्छेदक रूपमेव तत्र साध्यत्वं भवति। क्रियापदेन फलस्यापि बोधः भवति। अतः अत्र क्रियापदेन फलस्य यथा निवृत्तिः स्यात् इत्येतदर्थम् अत्र साध्यत्व प्रतीतिः इति प्रतिपादयति। तर्हि निवर्तनार्थके कारक शब्दे
तर्हि एतावता किम् आगतं, यदि क्री धातुः निवर्तनार्थकः तर्हि कारकशब्दः अपि निवर्तनार्थकः एव भवति। तर्हि निवर्तनार्थके कारकशब्दे सम्बन्ध्याकाङ्क्षायां, तर्हि तत्र सम्बन्धिनः नितरां तत्र अपेक्षा भवति, आकाङ्क्षा भवति। नाम किं निर्वर्तयति इत्थं भूता तत्र आकाङ्क्षा अवश्यम् उदेति। तर्हि आकाङ्क्षायाः पूर्त्यर्थं तत्र किम् उपतिष्ठते, तदा वदति आकाङ्क्षायां सैव संबध्यते, सैव नाम सा क्रिया एव अत्र संबध्यते इति। तेन प्रकृतार्थ सिद्धिः, तेन तत्र क्रियात्वं सिद्ध्यति, नाम क्रियाजनकत्वम् इत्यर्थस्य सिद्धिः। अतएव महाभाष्ये साधकं निवर्तकं कारक संज्ञं भवति इति वक्तव्यमिति भाष्यकारेण तत्र प्रोक्तमस्ति। साधकं निवर्तकं कारक संज्ञं भवति इति वक्तव्यम्। एवं तर्हि सामान्य भूत क्रिया वर्तते इति भाष्य प्रामाण्यादेव अस्माभिः किमुच्यते, अत्र तत्र निवर्तकत्वं कारकत्वं यदा उच्यते तर्हि आकाङ्क्षा तत्र उदेति। किं निवर्तकं, तदा तत्र आकाङ्क्षा बलादेव सामान्य भूता क्रिया वर्तते इति भाष्यकारः तत्र कारके इति सूत्रे कथयति। तस्याः, तर्हि सामान्य भूताया क्रिया, तस्याः क्रियायाः निवर्तकः एव कारकं भवति। एवं च किमागतं, क्रिया निर्वर्तकं कारकं, तस्यैव सरलेन शब्देन क्रिया जनकत्वं कारकत्वम् इत्युच्यते। एवं च क्रिया जनकत्वं कारकत्वं यदा उच्यते तदा जन्यता एकत्र भवति, एकत्र जनकता भवति। क्रियायां जन्यता तिष्ठति, कारके जनकता तिष्ठति। तत्र निरूपितत्व संबंधेन जन्य जनकयोः अन्वयः भवति। अतः अन्वयं कृत्वा अस्माभिः लिख्यते क्रियानिष्ठ जन्यता निरूपित जनकतावत्वं कारकत्वम्। तर्हि कारकस्य किं लक्षणम् आगतं, क्रियानिष्ठ जन्यता निरूपित जनकतावत्वं कारकत्वम्। तर्हि इदं यत् कारकस्य लक्षणम् आगतं तस्य यथा देवदत्तः पचति इत्यत्र वयम् एतस्य लक्षणस्य समन्वयं कुर्मः। पचति देवदत्तः इत्यत्र विक्लिप्त्यनुकूल फूत्कारादिरूपाया क्रिया तत्क्रियां प्रति देवदत्तस्य जनकत्वं वर्तते। पश्यन्तु, देवदत्तः पचति, इदानीम् अत्र देवदत्तस्य कर्तृत्वं प्रतिपादनीयमस्ति। तर्हि देवदत्तस्य कर्तृत्वं कदा प्रतिपादयितुं शक्यते, यदा क्रियानिष्ठजन्यता निरूपित जनकतावत्वं देवदत्ते भविष्यति, तदानीमेव देवदत्तस्य कारकत्वं वक्तुं शक्यते। यथा प्रकृते पचति इत्यत्र पचधात्वर्थः विक्लिप्त्यनुकूल व्यापारः, स च व्यापारः अनेकविधः। फूत्कार रूपः, अधस्संतापन रूपः, चुल्युपरि धारण रूपः, एवं भूतः यः व्यापारः अस्ति स एव व्यापारः क्रियापदेनापि अस्माभिः वैयाकरणैः व्यवह्रियते। यतो हि भूषणे व्यापारो भावना सैवोत्पादना सैव च क्रिया इति व्यापारः भावना क्रिया उत्पादना एभिः शब्दैः अस्माभिः शाब्दिकैः क्रियायाः व्यवहारः क्रियते। एवं च विक्लिप्त्यनुकूल व्यापार रूपाया क्रिया अस्ति, तत्क्रियां प्रति देवदत्तस्य जनकत्वम् अस्ति। अतः देवदत्तस्य अत्र कारकत्वं भवति। एवं च पचधात्वर्थनिष्ठाया विक्लिप्ति जनकाया क्रिया, विक्लिप्ति रूपाया क्रिया, तस्याः क्रियायाः जनकः देवदत्तः भवति। अतः क्रियाजनकत्वं देवदत्ते तिष्ठति, तस्मात् देवदत्तस्य कारकत्वं तदेव मया अत्र लिखितमस्ति। अतः देवदत्तस्य कारकत्वम्, अत्र पचधात्वर्थ व्यापारस्य देवदत्तः जनकः। अतः पचधात्वर्थ व्यापार निष्ठा या जन्यता तदेव अत्र विशदीक्रियते।
पचधात्वर्थ व्यापार निष्ठा या जन्यता तादृश जन्यता निरूपिता जनकता देवदत्ते तिष्ठति तस्माद् देवदत्तस्य कर्तृत्वं सुस्थिरं ततश्च देवदत्तस्य भवति कारकत्व व्यवहारः। कर्तृकारके इदानीं पश्यन्तु, कर्तृकारके कारकत्वं यथा अस्माभिः साक्षात् वक्तुं शक्यते तथैव अन्येषु कारकेषु एतादृशं यल्लक्षणं तल्लक्षणस्य साक्षात् तत्र समन्वये क्लेशः अस्ति। अतः किञ्चित् अस्माभिः अत्र लिख्यते कर्तृकारके प्रकृतधातुपात व्यापार जनकत्वात् कर्तुः कारकम् अस्ति। नाम प्रकृतधातुः पचधातुः तद्धातु विशिष्टः व्यापारः विक्लिप्त्यनुकूल व्यापारः तद्व्यापार जनकत्वात् कर्तुः कारकं भवति। एवमेव ग्रामं देवदत्तः गच्छति इत्यत्रापि संयोगानुकूल व्यापार जनकत्वं देवदत्ते तिष्ठति अतः देवदत्तस्य कारकत्वम्। एवमेव देवदत्तः पठति इत्यत्र अध्ययनानुकूल व्यापार रूप क्रियायाः जनकः देवदत्तः अतः देवदत्तस्य कारकत्वं भवति। अन्यत्र सर्वत्रापि अर्थात् कर्तृकारकस्य क्रियाजनकत्वम् अस्माभिः साक्षात् वक्तुं शक्यते, किन्तु कर्मकारकस्य करणकारकस्य संप्रदानकारकस्य अपादानकारकस्य अधिकरणकारकस्य कारकत्वम् एवं वक्तुं न शक्यते। कथं वक्तुं शक्यते तदुच्यते अन्येषु कारकेषु तु प्रकृतधातुपात व्यापार अवाचकत्वात्। नाम प्रकृतधातूनां वाक्ये प्रयुक्तः यः धातुः भवति तद्धात्वर्थरूपः यः व्यापारः तद्व्यापार अवाचकत्वं भवति इतरकारकेषु। एवं किल प्रकृतधातुपात व्यापार अवाचकत्वात् तर्हि तत्र कश्चन व्यापारः अवश्यं तिष्ठति, यतोहि व्यापारं विना कारकत्वं वक्तुमेव न शक्यते खलु। तर्हि अवान्तर व्यापारस्य सत्त्वात् कारकत्वं नाम प्रकृतधातुपात व्यापार जनकत्वं कर्मादिषु कारकेषु नास्ति, किन्तु प्रधान क्रिया निष्पादक रूप अवान्तर व्यापारस्य सत्त्वात् कर्मादिकारकान्यपि क्रियाजनकान्येव अवान्तर व्यापारस्य सत्त्वात् कारकत्वम्। अत्र टङ्कणदोषाः सन्ति। उक्तञ्च नागोजी भट्टेन स्वास्वा अवान्तर क्रिया द्वारा प्रधान क्रिया निष्पादकत्वम्। अतएव नागेशेन प्रोक्तं स्वास्वा अवान्तर क्रिया द्वारा प्रधान क्रिया निष्पादकत्वम् इति। नाम इतरेषु कर्मादिषु कारकेषु प्रधान क्रिया जनकता नास्ति, अपितु प्रधान क्रिया जनके कश्चन अवान्तर व्यापारः तत्र कर्मादिषु भवति। एवं मास्तु एवं मास्तु करोतु, नो चेत् रिमूव् करोमि अहं। कः अस्ति? एकवारं रिमूव् करोमि चेत् पुनः भवान् अत्र आगन्तुं न शक्नोति। अस्तु, तण्डुलं पचति इत्यत्र तु तर्हि कर्म कारके कथं कारकत्व व्यवहारः? तर्हि वदति तण्डुलं पचति इत्यत्र तु फलाश्रयत्वात् तण्डुल रूप कर्मणः कारकत्वं। नाम तण्डुलस्य कारकत्वम् अत्र अन्येन प्रकारेण अस्ति। तण्डुलं पचति इत्यत्र तण्डुलस्य कर्मकारकस्य कारकत्वं कथं? तर्हि विक्लिप्त्यनुकूलः यः व्यापारः अस्ति तद्व्यापारजनकत्वम् अत्र नास्ति, किन्तु विक्लिप्त्यनुकूलः यः व्यापारः अस्ति तत्र बहवः व्यापाराः भवन्ति। तर्हि व्यापाराणां समुदायः एव क्रिया इत्यस्माभिः उच्यते। यतोहि तथैव अस्माकम् अनुभवः अस्ति। पचति इति यदा वयं ब्रूमः तदानीं कदाचित् माता चुल्ली उपरि पात्रं धृत्वा अन्यत्र गत्वा यत्किंचित् कार्यं करोति तदानीं कश्चित् तत्र पृच्छति भवती किं करोति? तदानीं अन्यस्मिन् कर्मणि सति अपि सा माता ब्रूते पचामि। नाम तदानीं अन्यस्मिन् कर्मणि अस्ति, तथापि सा वदति पचति। नाम तावद् आभ्यन्तरे नाम
पात्र प्रक्षालन वेलायामपि सा वदति पचति। यतो हि सर्वेपि व्यापाराः पच धात्वर्थ व्यापार कुक्षिप् प्रविष्टाः इति कृत्वा व्यापाराणां समूहः एव तत्र क्रिया भवति। तर्हि फलाश्रयत्वात् तण्डुलरूपकर्मणः कारकत्वं भवति। एवमेव काष्ठैः पचति इत्यत्र फल अव्यवधानेन व्यापाराश्रयत्वात् करणस्य कारकत्वं भवति। भिक्षुकाय ददाति इत्यत्र फलोद्देश्यत्वेन संप्रदानस्य कारकत्वं भवति। अश्वात् पतति इत्यत्र अवधित्वेन अपादानकारकत्वं भवति। कर्तृकर्मद्वारक व्यापाराश्रयत्वम् अधिकरणकारकत्वं भवति। इति रीत्या सर्वेषां तत्र कारकत्वं साधितमस्ति। तर्हि एतावता क्रियानिष्ठजन्यता निरूपित जनकतावत्वं कारकत्वम् अस्माभिः कारकस्य स्वरूपं ज्ञातम्। तर्हि एतत् स्वरूपम् अथवा कारकस्य इदं लक्षणम् अस्माभिः कृतम्। तर्हि कारकस्य इदं यत् लक्षणम् अस्ति तत् लक्षणम् अस्माभिः किमर्थं क्रियते? लक्षणस्यापि लक्षणं किं भवति? तदात्र किञ्चित् मया लिखितं। व्यावृत्तिर्व्यवहारो वा लक्षणस्य प्रयोजनम्। तर्हि कारकस्य लक्षणं यदस्माभिः कृतमस्ति तल्लक्षणस्य किं प्रयोजनम् इति तत्र प्रश्नः जागर्ति। व्यावृत्तिः व्यवहारो वा लक्षणस्य प्रयोजनम्। नाम व्यावृत्तिर्भवतु व्यवहारो जायताम्। एतदर्थं तत्र लक्षणम् अस्माभिः यस्य कस्यचिदपि पदार्थस्य विधीयते। व्यावृत्तिः नाम इतरभेदानुमितिः। तत्र व्यावृत्ति इत्यस्य अर्थः इतरभेदानुमितिः। इतरभेदः क्व भवति? यः यस्मात् व्यावर्त्यते। अत्र कारकं किं व्यावर्तयति? अत्र कारकं संबंधं व्यावर्तयति। अतः संबंधात् भिन्नः कारकं भवति। नाम व्यावृत्ति व्यवहारः। तर्हि कारकस्य यल्लक्षणम् अस्माभिः कृतमस्ति तेन लक्षणेन कस्य व्यावृत्तिर्भवति? संबंधस्य। यतो हि रामस्य पुस्तकम् अस्ति इत्यत्र रामरूप संबंधस्य नाम षष्ठी संबंधस्य तत्र कारकत्वं नास्ति। यतो हि तत्र याकादिदपि क्रिया न जन्या भवति। इति कृत्वा तस्य संबंधस्य व्यावृत्तिः अत्र जायते एतेन लक्षणेन। तस्मात् अतः संबंधात् भिन्नः एव कारकं भवति। तथा च कारकं स्वेतर समस्त भिन्नं क्रियाजनकत्वात् यन्नैवं तन्नैवं इति एवं रीत्या अस्माभिः लक्षण विषये उच्यते। तर्हि व्यवहारः कर्तृकारकं कर्मकारकं संप्रदानकारकं अपादानकारकं अधिकरणकारकं इत्येवं रीत्या व्यवहारः जातः। संबंधस्य व्यावृत्तिः जातः। कथं जातः? क्रियानिष्ठजन्यता निरूपित जनकतावत्वम् इत्थं भूत कारकलक्षणेन। एवं इदानीं कारकस्य लक्षणं यत् कृतमस्ति तल्लक्षणं ब्राह्मणस्य पुत्रं पन्थानं पृच्छति इत्यत्र संबन्धरूपस्य ब्राह्मणस्य कारकत्वं नास्ति। यतो हि कारकाणि षट् कर्ता कर्म च करणं संप्रदानं तथैव च अपादानम् अधिकरणम् इत्याहु कारकाणि षट्। एवं रीत्या षट् कारकाणि सन्ति। तर्हि षट्सु कारकेषु संबंधस्य कारकत्वं नास्ति। यदि च संबंधस्य कारकत्वं स्यात् तर्हि का आपत्ति? षष्ठ्याः संबंधत्वं यदस्ति तस्यापि कारकत्वं स्यात् चेत् तर्हि का आपत्ति? तद्विषये अत्र किञ्चित् निरूप्यते। तर्हि एकं वाक्यं वयं स्वीकुर्मः। ब्राह्मणस्य पुत्रं पन्थानं पृच्छति। अत्र वाक्ये यदि ब्राह्मणस्य कारकत्वं स्यात् तर्हि का क्षतिः? किं वा स्यात् यदि कारकत्व व्यवहारः स्यात्? किन्तु एतस्य लक्षणस्य प्रयोजनं मया प्रतिपादितं। ब्राह्मणस्य कारकत्वं यथा न भवतु तथा अस्माभिः लक्षणं कारकस्य करणीयम्। यदि च कारक ब्राह्मणस्य कारकत्वं स्यात् तर्हि का आपत्तिः? तर्हि तत्र द्वितीयापत्तिः। यथा पुत्रं पन्थानं पृच्छति इत्यत्र पुत्रस्य द्वितीया विभक्तिः, पन्थानम् इत्यस्यापि द्वितीया विभक्तिः, तथैव ब्राह्मणस्यापि द्वितीयापत्तिः तन्मा भूत्। एतदर्थं प्रकृते
तावत् कारकत्वं परिष्क्रियते, कारकत्वं अंगीक्रियते। नाम अत्र ब्राह्मणस्य न कारकत्वं पुत्रेण अन्यथा सिद्ध्या क्रियाजनकत्वात्। अत्र अभिप्रायः एवम् अस्ति, पंथानं पृच्छति, पुत्रं पंथानं पृच्छति इत्यत्र प्रकृते पश्यन्तु, स्थलद्वये तावत् कर्मत्वम् अस्ति, पुत्रपदार्थे अपि कर्मत्वम् अस्ति, एवं च मार्गः पथः अपि कर्मत्वम् अत्र अस्ति। तर्हि अकथितं च इति सूत्रेण पथः कर्मसंज्ञा अस्ति, कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण पुत्रस्य कर्मसंज्ञा अस्ति। नाम कर्मयुक् स्यादकथितम्, अकथितं च इति सूत्रेण अपादानादि विशेषैः अविवक्षितं कारकं कर्म भवति इति तत्र उक्तमस्ति। तदपि कर्मयुक् कर्मणा संबन्धः स्यात् तदानीमेव तत्र कर्मत्वम् अस्माभिः अपादानादीनाम् अविवक्षां कृत्वा कर्मणः विवक्षा क्रियते। अत्र ब्राह्मणस्य न कारकत्वं पुत्रेण अन्यथा सिद्ध्या क्रिया अजनकत्वात्। इदानीम् अत्र पश्यन्तु, अकथितं च सूत्रेण प्रकृते यथा पथः, अकथितं च इत्यनेन सूत्रेण यथा पुत्रस्य कर्म संज्ञा अस्ति, यतो हि पुत्रस्य ब्राह्मणः कर्मरूप संबंधः, ब्राह्मणस्य च पुत्रेण सह अपि कर्मरूप संबंधः अस्ति। एवं च कर्मयुक्तत्वात् ब्राह्मणस्यापि अकथितं च इत्यनेन सूत्रेण तत्र कर्तृत्वं प्राप्तं। तर्हि भवतां मनसि अयं प्रश्नः स्यात्, गुरवः अपादानादि प्रसक्तं भवति, तदानीं प्रसक्तस्य अविवक्षां कृत्वा तत्र कर्म संज्ञा विधीयते। अत्र ब्राह्मणे किं कारकं प्रसक्तं, किमपि कारकम् अत्र न प्रसक्तं, तर्हि अप्रसक्तौ अत्र कथम् अपादानादीनाम् अविवक्षां कृत्वा कर्मणः विवक्षा कर्तुं शक्यते इति चेत् सत्यम् अत्र अस्ति, अप्रसक्ति अत्रापि अस्ति। पश्यन्तु, तत्र अकथितं च इति सूत्रस्य व्याख्यानवेलायां तत्र अस्माभिः किमुच्यते, नाम कर्मणः विवक्षा सर्वथा यत्किंचित् कारक प्राप्तिपूर्विका भवति इति नास्ति। तत्र द्विधा व्युत्पत्ति, नाम द्विधा अस्माभिः प्रतिपादनं कृतमस्ति। कर्मणः विवक्षा यत्किंचित् कारक प्राप्ति पूर्विका भवति, क्वचित् च यत्किंचित् कारक अप्राप्ति पूर्विका भवति। यतो हि बलिं याचते वसुधाम् इत्यत्र बलेः यत् कर्मत्वं, तत्र बलिं याचते वसुधाम् इत्यत्र यत् बलेः कर्मत्वं प्रतिपादितमस्ति, तत्र कर्मणः विवक्षा यत् किंचित कारक अप्राप्त पूर्विका एव विवक्षा अस्ति। तथैव प्रकृतेपि ब्राह्मणस्यापि यत् किंचित कारक अप्राप्त पूर्विका विवक्षा यदा क्रियते, तदानीं तत्र कर्मणः विवक्षायां द्वितीया प्राप्नोति। सा द्वितीया यथा न स्यात् तथा अस्माभिः कारकत्वं स्वीकरणीयं भवति। यदा तु क्रियाजनकत्वं कारकत्वम् इति लक्षणं क्रियते, तदानीं ब्राह्मणस्य क्रियाजनकत्वं नास्ति, पुत्रेण अन्यथा सिद्ध्या इति तत्र हेतु, पुत्रेण अन्यथा सिद्धा। इदानीम् अत्र किञ्चित् इतोपि विचारयामि। क्रियानिष्ठ जन्यता निरूपित जनकतावत्वं यल्लक्षणं कृतमस्ति, तत्र जन्यता कारणता रूपा अस्ति। एवं च जन्यता कथं भूता अस्ति, कारणता रूपा। तर्हि क्रियानिष्ठ कार्यता निरूपित कारणतावत्वं कारकत्वम् इति फलितार्थः तत्र आयाति। तर्हि कारणत्वं किं भवति, अत्र मया लिखितमस्ति, कारणत्वं तु कार्यपूर्ववृत्तित्वं। नाम यत्किंचित् कार्यं भवति
तत् कार्यस्य प्राक् कार्यात् प्राक् तत्र कारणत्वं करणत्वं तिष्ठति। इदानीं यथा एकम् उदाहरणं वयं स्वीकुर्मः। कुलालः दण्डेन घटं करोति, तर्हि इदानीं कुलालः दण्डेन घटं करोति, तर्हि अत्र कुलालः यः अस्ति तस्मिन् करणत्वं नास्ति, दण्डेन अन्यथा सिद्ध्या। नाम दण्डेनैव क्रियाजनकत्वे सिद्धे तत्र कारणत्वं पुनः कुलाले नास्ति। तथैव प्रकृतेपि क्रियाजनकता ब्राह्मणे न वर्तते, यतो हि मार्गविषयणीया प्रश्नरूपा क्रिया सा तु पुत्रादेव जायते। अतः अत्र ब्राह्मणः क्रियां न जनयति, अन्यथा सिद्ध कारणत्वं प्रतिबध्नाति। नागेशेन तत्र शेखरे लिखितम् अन्यथा सिद्धि कारणत्वं प्रतिबध्नाति। अन्यथा सिद्धत्वं नाम किम्? अन्यथा सिद्धः इति पदार्थः कः? तदा अत्र उच्यते अन्यथा सिद्ध शून्यस्य नियता पूर्ववर्तिता। अधा अन्यथा सिद्धत्वम् अवश्य क्लिप्त नियत पूर्ववर्तिभिरेव कार्य संभवे तदभिन्नः अन्यथा सिद्धः। अवश्य क्लिप्त नियत पूर्ववर्तिभिः यथा अत्र प्रकृते मार्ग विषयणीया प्रश्न रूपा क्रिया अस्ति, तस्याः क्रियायाः पुत्रादेव उपशमनम् उत्पत्तिर्भवति। अतः पुत्रेणैव प्रश्नरूपायाः क्रियायाः जन्यत्वे सिद्धे तत्र ब्राह्मणस्य जनकत्वं न भवति, यतो हि पुत्रेणैव तत्क्रियाजन्यत्वं साधितमस्ति। एवं च कारणत्वम् अन्यथा सिद्ध शून्यस्य भवति। यदि च पुत्रेण अन्यथा सिद्धि न स्यात् तदानीं ब्राह्मणस्य कारकत्वं वक्तुं शक्येत। अन्यथा सिद्ध शून्यस्य नियता पूर्ववर्तिता भवति। यदा अन्यथा सिद्धं भवति तदा कारणं तत्र न तिष्ठति, नियत पूर्ववर्तिता तु भवत्येव। अन्यथा सिद्धत्वं नाम अवश्य क्लिप्त नियत पूर्ववर्तिभिरेव कार्य संभवे तदभिन्नः। तदभिन्नः नाम अन्यथा सिद्ध भिन्नः इत्यर्थः। कार्य संभवे तदभिन्नः अन्यथा सिद्धः। कारणत्वं तु कार्य पूर्ववर्तित्वम् इति आगतम्। इदानीं कारकस्य लक्षणम् अस्माभिः आगतमस्ति। मातुः स्मृत मातुः स्मरति नटस्य श्रुतम् इत्यादीनामपि कारकत्वं तत्र प्राप्नोति, यतो हि श्रुतक्रियां प्रति नटस्य साक्षात् क्रियाजनकत्वम् अस्ति। मातुः स्मरति इत्यत्र मातुः अपि साक्षात् क्रियाजनकत्वम् अस्ति, तर्हि तत्र संबन्धस्यापि कारकत्वापत्तिः अस्ति। तस्मात् अस्माभिः वैयाकरणैः कारकाधिकार पठितत्वे सति क्रियानिष्ठजन्यता निरूपित जनकतावत्वं कारकत्वम् इति प्रतिपाद्यते। तदानीम् अत्र संबन्धस्य कारकाधिकार पाठ्यः नास्ति। तस्मात् तत्र क्रिया साक्षात् क्रिया जनकत्वेपि कारकत्व व्यवहारः न भवति इति शाब्दिकः प्रतिपादयन्ति। इदानीम् एकः विषयः इतोपि अत्र अस्ति। श्रीमता भट्टोजी दीक्षितेन क्रिया अन्वयित्वं कारकत्वम् इत्युक्तमस्ति। नागेश भट्टेन तद अनुयायिभिश्च क्रियाजनकत्वं कारकत्वम् उक्तमस्ति। वस्तुतः क्रियान्वयित्वं कारकत्वम् इति कथने अपि काचित् अत्र क्षतिर्नास्ति, यतो हि यथा क्रियाजनकत्वं कारकत्वम् इति लक्षणं स्वीक्रियते तदानीं ब्राह्मणस्य पुत्रं पन्थानं पृच्छति इत्यत्र ब्राह्मणस्य कारकत्वं नास्ति। तथैव खलु तत्रापि वक्तुं शक्यते। नाम तत्र केचन प्रतिपादयन्ति भट्टोजी दीक्षितस्य मते ब्राह्मणस्य पुत्रं पन्थानं पृच्छति इत्यत्र ब्राह्मणस्य कारकत्वं सेत्स्यति, यतो हि तत्र क्रियान्वयित्वम् इति उच्यते। तदानीं ब्राह्मणस्य परंपरा संबंधेन तत्र प्रच्छधात्वर्थ क्रियायाम् अन्वयः अस्ति। यथा पुत्रस्य साक्षात् अन्वयः अस्ति तथैव परंपरया तत्र ब्राह्मणस्यापि अन्वयः अस्ति इति कृत्वा ब्राह्मणस्य तत्र क्रियान्वयित्वात् कारकत्वम् आगच्छति।
तदा तत्र दीक्षितस्य अनुयायिनः कथयन्ति साक्षात् क्रियाजनकत्वमेव कारकत्वम् अस्माभिः स्वीक्रियते। साक्षात् क्रियाजनकत्वं तत्र नास्ति इति कृत्वा कुत्र नास्ति, ब्राह्मणे नास्ति, तस्मात् ब्राह्मणस्य साक्षात् क्रियान्वयित्वं ब्राह्मणे नास्ति, तस्मात् ब्राह्मणस्य कारकत्व व्यवहारः नास्ति। एवं ते तत्र प्रतिपादयन्ति। किन्तु शब्दरत्ने तत्र हरिदीक्षितेन क्रियान्वयित्वं कारकत्वम् इति यदि कारकस्य स्वरूपं प्रतिपाद्यते तदानीं भगवता भाष्यकारेण उक्तस्य एकस्य वाक्यस्य असंगत्यापत्तिः तच्च वाक्यं भवति कारकाणां भावनान्वयः। कारकाणां भावनान्वयः इति भगवता भाष्यकारेण वाक्यं प्रोक्तमस्ति। एतस्य वाक्यस्य तत्र असंगत्यापत्तिः असंगतिर्भविष्यति यदि क्रिया अन्वयित्वं कारकत्वं। कथम् एकवारं तत्र वयं विचारयामः, यतोहि अयं विषयः आवश्यकः अस्ति। क्रिया अन्वयित्वं कारकत्व पक्षे अयं दोषः मुख्यः कश्चन अस्ति। इदानीं पश्यन्तु, तत्र शाब्दबोधः न भविष्यति। कारकाणां भावनान्वयः इत्यत्र भट्टोजी दीक्षितस्य मते तत्र शाब्दबोधः अनापत्तिः। शाब्दबोधः इत्युक्ते तत्र कुत्र भवति शाब्दबोधः नाम उद्देश्यतावच्छेदक विधेयतावच्छेदकयो यत्र भेदः भवति तत्रैव शाब्दबोधः भवति। नाम शाब्दबोधं प्रति उद्देश्यतावच्छेदकस्य विधेयतावच्छेदकस्य यत्र धर्मभेदः भवति तत्रैव शाब्दबोधः जायते। नाम अभेदबोधे एवं च प्रकृते तत्र विधेयता उद्देश्यता विधेयता तत्रैव भवति यत्र अस्माभिः किंचित् अपूर्वं विधीयते। उद्देश्यता यत्किंचित् उद्देश्य अस्माभिः किंचित् विधीयते। यथा एकम् उदाहरणं वयं स्वीकुर्मः, नीलः घटः इत्यत्र घटे नीलत्वं विधीयते। तर्हि घटः कीदृशः अस्ति, घटः नीलः अस्ति, तर्हि घटम् उद्दिश्य अस्माभिः नीलत्वं विधीयते। तर्हि प्रकृते उद्देश्यता घटे अस्ति, विधेयता नीले अस्ति। तर्हि उद्देश्यता वच्छेदकं घटत्वं भवति, विधेयता वच्छेदकत्वं नीलत्वं भवति। तर्हि उद्देश्यता वच्छेदकत्वेन घटत्वस्य ज्ञानं, विधेयतावच्छेदकत्वेन नीलत्वस्य ज्ञानं। तर्हि उद्देश्यतावच्छेदक विधेयतावच्छेदकयोः तत्र भिन्नः भिन्नः धर्मः जायते। तत्र धर्मभेदः वर्तते। स्वरूप नाम उद्देश्यतावच्छेदकं भिन्नं, विधेयतावच्छेदकं भिन्नं। एवं रीत्या तत्र शाब्दबोधं प्रति उद्देश्यतावच्छेदक विधेयतावच्छेदकयो धर्मभेदात् तत्र शाब्दबोधः भवति। नाम नीला भिन्नः घटः, नीलत्वावच्छिन्ना नीलनिष्ठा या घटत्वावच्छिन्ना घटनिष्ठा या उद्देश्यता तादृश उद्देश्यता निरूपिता नीलत्वावच्छिन्ना नीलनिष्ठा विधेयता इत्याकारकः तत्र शाब्दबोधः जायते। प्रकृते किमस्ति, कारकाणां भावनान्वयः इत्यत्र शाब्दबोधः न भविष्यति। भट्टोजी दीक्षितस्य मते कथं न भविष्यति? इदानीं कारकाणां भावनान्वयः, कारकम् इत्युक्ते दीक्षित मते कः भवति? क्रियान्वयः। तर्हि कारक शब्दार्थः क्रियान्वयः। एवं च भावनान्वयः इत्यत्र भावना इत्यत्रापि क्रिया एव। तर्हि भावनान्वयः तत्रापि अर्थः भवति भावनान्वयः। एवं च अत्र उद्देश्यता कारके वर्तते। भगवता भाष्यकारेण उक्तं यद् वाक्यं तस्मिन् वाक्ये कारकाणाम् इत्यत्र उद्देश्यता, भावनान्वयः इत्यत्र विधेयता। भट्टोजी दीक्षितस्य मते उद्देश्यतावच्छेदकं किं भवति? क्रियान्वयित्वं। विधेयतावच्छेदकं किं भवति? क्रियान्वयित्वं। यतोहि कारकाणां कारक शब्दस्य अर्थः क्रियान्वयः। तर्हि क्रियान्वयित्वम् उद्देश्यतावच्छेदकं भवति, विधेयतावच्छेदकम् अपि क्रियान्वयित्वं भवति। एवं च उद्देश्यतावच्छेदकं क्रियान्वयित्वं,
विधेयतावच्छेदकमपि क्रियान्वयित्वं तर्हि शाब्दबोधे तद्धर्मभेदः कारणं भवति। प्रकृते उद्देश्यतावच्छेदक विधेयतावच्छेदकयो ऐक्याद तद्धर्मभेदाभावात् प्रकृते शाब्दबोधा अनुपपन्नः शाब्दबोधः न भविष्यति इति भाष्यकारस्य वचनं। तेन वचनेन सह दीक्षितस्य यल्लक्षणं तल्लक्षणं संगतिं न प्राप्नोति इति कृत्वा नागेश भट्टेन क्रियाजनकत्वं कारकत्वम् उक्तम्। इत्थं भूतं यदा कारकस्य लक्षणम् उररीक्रियते तदानीं कारकाणाम् इत्यत्र कारकपदार्थः क्रियाजनकत्वम् एवं च क्रियाजनकत्वरूप उद्देश्यतावच्छेदकं भिन्नं भवति, क्रिया अन्वयित्व रूप उद्देश्यतावच्छेदकं भिन्नं भवति। तर्हि तद्धर्म भेदस्य सत्वात् तत्र शाब्दबोधा भवत्येव इति मन्मते दोषः नास्ति। तस्मात् क्रियान्वयित्वं कारकत्वं यदुक्तं तन्न समीचीनम् इति। अनन्तरं तत्र दीक्षितस्य अनुयायिभिः अयं यः दोषः अस्ति तद्दोषस्य निराकरणं टीकाग्रन्थेषु कृतमस्ति। अधिकम् अस्माभिः ज्ञेयं तर्हि ताः टीकाः द्रष्टव्याः। इदानीं कर्तृकारकविषयं किञ्चित् सामान्येन उक्त्वा गच्छामि, यतोहि बहु किमपि अत्र मया लिखितमस्ति। स्वतन्त्रा कर्ता इति सूत्रेण कर्तृसंज्ञा भवति। तर्हि कर्तृत्वं नाम किं भवति? व्यापारतावच्छेदक संबंधेन प्रकृतिधातुवाच्य प्रधानीभूत व्यापार आश्रयत्वं कर्तृत्वम् इति कर्तृत्वं भवति। कर्तृकारकस्य लक्षणं व्यापारतावच्छेदक संबंधेन प्रकृतिधातुवाच्य प्रधानीभूत व्यापार आश्रयत्वं कर्तृत्वम्। व्यापारतावच्छेदक संबंधः इत्यस्य प्रयोजनमस्ति। यदि व्यापारतावच्छेदक संबंधेन प्रकृत धातुवाच्य प्रधानीभूत व्यापाराश्रयत्वं कर्तृत्वम् इति न दीयते तदानीं तत्र पाषाणादीनामपि कर्तृत्वापत्तिर् भविष्यति। काष्ठैः पचति इत्यत्र काष्ठादीनामपि कर्तृत्वापत्तिर् भविष्यति। तन्मा भूत् एतदर्थं येन केनचित् संबंधेन व्यापाराश्रयत्वं कर्तृत्वं नास्ति, अपि तु व्यापारतावच्छेदक संबंधेनैव। व्यापारतावच्छेदकः संबंधः कः भवति? किमर्थम् एतादृशः तत्र संबंधः अंगीकार्यः? यतोहि कालिक संबंधः तावत् सर्वत्रापि भवति। यथा कालिक संबंधेन अहम् इदानीं लक्ष्मणपुरे अस्मि, भवन्तः यत्र सन्ति कालिक संबंधेन दर्भंगायामपि सन्ति, किन्तु कालिक संबंधः वृत्तिता नियामक संबंधः इति अस्माभिः न स्वीक्रियते। नैयायिकानां तथैव उद्घोषः, नाम व्यवहारः तादृशः न भवति। कालिक संबंधेन अहं तत्र अस्मि, भवान् अत्र अस्ति इति अस्ति। यतोहि काले एव सर्वं जायते। कालकृत संबंधः सर्वेनापि वक्तुं सर्वैः सह वक्तुं शक्यते। अतः कालिक संबंधेन काष्ठैः पचति इत्यत्र काष्ठादीनाम् अपि व्यापाराश्रयत्वं प्रसक्तमस्ति। यतोहि यस्मिन् काले देवदत्ते व्यापारः भवति तस्मिन्नेव स एव कालः तत्र काष्ठकाले अपि तिष्ठति। कालिक संबंधेन काष्ठस्यापि कर्तृत्वं भविष्यति। तन्मा भूत् एतदर्थं व्यापारतावच्छेदक संबंधेनैव गृहीतमस्ति। एतस्य समन्वयः अपि अग्रे अस्ति। देवदत्तः पचति इत्यत्र प्रकृतधातुः पचधातुः तद्धातुवाच्य प्रधानीभूत व्यापारः विकृत्यनुकूल व्यापारः तादृश व्यापार आश्रयत्वं देवदत्तस्य, अतः देवदत्तस्य कर्तृत्वं सिद्धमस्ति। इदानीं लक्षणे यानि यानि पदानि आगतानि तेषां पदानां तत्र किम् औचित्यमस्ति इति अस्माभिः सर्वं लिखितमस्ति। अतः देवदत्तस्य कर्तृसंज्ञा भवति। सत्यां च कर्तृसंज्ञायाम् उक्ते कर्तरि प्रथमा प्रवर्तते। प्रकृतधातुवाच्य प्रधानीभूत व्यापाराश्रयत्वं कर्तृत्वम् इति स्वीकारादेव माशेषु अश्वं बध्नाति इत्यत्र अश्वस्य गलविल अधः संयोगानुकूल व्यापार आश्रयत्वेपि नमाशानां कर्मत्वम्। अश्वस्य कुतः न भवति? अश्वस्य प्रकृतधातुवाच्य प्रधानीभूत व्यापार आश्रयत्वेपि नमाशानां कर्मत्वम्। यतोहि प्रकृतधातुः तत्र गलविल अधः भक्षण धातुः नास्ति, प्रकृतधातुः तु बध्नाति इत्यस्ति। एवमपि प्रकृतधातुपदस्य उपादानेपि रामः बाणेन बालिनं हन्ति इत्यादौ बाणस्यापि कर्तृत्वापत्तिः। यतोहि हनधातुवाच्यः व्यापारः प्राणवियोगानुकूल व्यापारः
तादृश व्यापाराश्रयः यथा रामा तथा बाणोऽपि अतः कर्तृत्वं बाणस्य दुर्वारम् इति चेन्न तर्हि तत्र लक्षणे इतोऽपि अस्माभिः पदं दीयते इतर व्यापार अनधीन व्यापार आश्रयत्वे सति व्यापारतावच्छेदक संबंधेन प्रकृतधातुवाच प्रधानीभूत व्यापाराश्रयत्वं कर्मत्वम् इत्थं भूतं लक्षणम् अस्माभिः दीयते। एवं च बाणे यो व्यापारश्च व्यापारः इतर व्यापार अधीन व्यापारः अस्ति। इतरः रामः रामवृत्तिः यः व्यापारः धनुराकर्षण रूप व्यापारः तादृश व्यापार अधीन व्यापारः बाणनिष्ठा व्यापारः अस्ति। अतः तादृश व्यापार आश्रयत्वात् बाणस्य कर्तृत्वं न भवति। इतर व्यापार अनधीन व्यापार आश्रयस्यैव कर्तृत्वं भवति। प्रकृत पद निवेशस्य किं फलमस्ति प्रधान पद निवेशस्य किं फलमस्ति लक्षणे प्रधान पद निवेशा भावे प्रकृत धातुवाच व्यापाराश्रयत्व मात्रे तु माताग्नेः माणवकं वारयति इत्यत्र माणवकस्यापि कर्तृत्वापत्तिः यतो हि वारिधात्वर्थः संयोगानुकूल व्यापार भावानुकूल व्यापारः तथा च संयोगानुकूल व्यापाराश्रयत्वात् माणवकस्य कर्तृत्वापत्तिः तद्वारणाय प्रधानपदनिवेशः आवश्यकः। वारयति इत्यत्र संयोगानुकूल व्यापार भावानुकूल यः व्यापारः अस्ति तस्मिन् व्यापारे यः प्रथमः व्यापारः अस्ति स च प्रथमः व्यापारः द्वितीये प्रधानीभूतः भवति तदेव अत्र मया निरूपितमस्ति। तन्निवेशे तु द्वितीये अभावानुकूल व्यापारे संयोगानुकूल व्यापारस्य विशेषणत्वात् न प्रधानता अतः प्रधानीभूत इति लक्षणे सन्निवेशः कृतः अस्ति। अन्यत् फलमपि अस्ति। यदि प्रधानपदस्य निवेशः न क्रियते चेत् नाम प्रकृत धातु उपात्त प्रधानीभूत व्यापाराश्रयत्वं कर्तृत्वम् इत्यत्र प्रधानपदस्य निवेशः न दीयते चेत् तदानीं सर्वेषां स्वस्वावान्तर क्रिया द्वारा प्रधान क्रिया निष्पादकत्वा सर्वेषामपि कर्तृत्वापत्ति अतः तन्माभूत एतदर्थं प्रधानपदस्य निवेशः आवश्यकम्। इतोपि प्रधानपद निवेशे भी कश्चन दोषः अस्ति। यज्ञदत्तेन तण्डुलं पाचयति इति वाक्ये यज्ञदत्तस्य कर्तृत्वापत्तिः यतो हि णिचः द्योतकत्वं प्रत्यानां द्योतकत्वम् अस्माभिः स्वीक्रियते किन्तु तत्र यज्ञदत्तस्य कर्तृत्वं यथा नाम यज्ञदत्तेन तण्डुलं पाचयति इत्यत्र यज्ञदत्तस्य कर्तृत्वापत्तिः यथा मा भूत् तदर्थं तत्र द्योतकस्य वाचकत्वम् अस्माभिः शाब्दिकैः उद्घोष्यते। द्योतकत्वं नास्ति णिचः द्योतकत्वपक्षे एव अयं दोषः अस्ति। अत्र सर्वं विवरणम् अत्र कृतमस्ति। अतएव श्रीमता नागेश भट्टेन अभिहितं णिचस्तु वाचकत्वमेव। अतः तत्र ण्यन्त धातु तत् प्रकृतिक धातु एतद् उभयवाच्य व्यापारयोः स्वास्वार्थं प्रति प्राधान्यात् देवदत्तेन यज्ञदत्तः पाचयति इत्यादौ प्रयोज्य व्यापारस्य कर्तृत्व सिद्धिः द्योतकत्वे तु नैतत् सिद्धेत् द्योतकत्वं णिचः नास्ति इति भवन्तः अवश्यं स्मरन्तु। अत्र संशयः कश्चित् अस्ति चेत् भवन्तः अनन्तरं ये अत्र वैयाकरणाः सन्ति प्रष्टुमर्हन्ति। अत्र तु एकहोरात्मकः एव कालः अस्ति इति कृत्वा सर्वमत्र प्रतिपादयितुम् अशक्यमस्ति। तथापि कारकत्वस्य यत् स्वरूपं मुख्यतया अत्र प्रतिपादनीयं तद् मया अत्र प्रतिपादितमस्ति। अत्रापि मया अग्रे प्रतिपादितमस्ति यथा पूर्वमुक्तं व्यापारतावच्छेदक सम्बन्धेनैव गृह्यते। ननु अत्र कथं व्यापारतावच्छेदक सम्बन्धाभावे कर्तृत्वापत्ति इति चेदुच्यते व्यापारतावच्छेदक सम्बन्धाभावे यत्किञ्चित् सम्बन्धेन व्यापाराश्रयत्वं कर्तृत्वम् इति अभ्युपगमे तु कालिक संबंधेन व्यापाराश्रयत्वं कर्तृत्वं वक्तव्यम्। तथा सति कालिक संबंधेन व्यापाराश्रयत्वं काष्ठेषु तण्डुलेषु च वर्तते तस्मात् कर्तृत्वापत्ति तत्र भवति। व्यापारतावच्छेदक संबंधदाने तु नाति प्रसंगः यतो हि पचधात्वर्थ व्यापारः फूत्कारा अधसंतापनत्वादिरूप व्यापारः व्यापारता फूत्कारादिषु वर्तते। व्यापारतावच्छेदकं भूतकारत्वादिकमेव भवति। एवं च व्यापारतावच्छेदक संबंधः भूतकारत्वादि रूपा एव तत् संबंधेन व्यापाराश्रयत्वं तु केवलं देवदत्तस्य कालिक संबंधः अत्र व्यावृता नाम निस्सारितः भवति। कर्मकारकम् अत्यन्तं तत्र नाम एकमासपर्यन्तं कर्मकारकम् अधिकृत्य कर्तृकारकम् अधिकृत्य अस्माभिः व्याख्यानं कर्तुं शक्यते। तत्र प्रकृत धातु उपात्त प्रधानीभूत व्यापार आश्रय अभिन्न आश्रय कर्तृवृत्ति व्यापार विशिष्ट फलाश्रित्व प्रकारिका इच्छोद्देश्यं कारकं सत्कर्म संज्ञं स्यात्। तत्र
फले यद् वैशिष्ट्यम् अङ्गीकृतमस्ति तत्र सम्बन्धद्वयेन अस्ति स्ववाचक धातुवाच्यत्व सम्बन्धेन स्वप्रयोज्यत्व सम्बन्धेन एतस्य सर्वस्यापि तत्र अस्माभिः समन्वयः कर्तुं शक्यते किन्तु समयाभावः नाम इतोपि 15 निमेषाः अतीताः स्ववाचक धातुवाचकत्व स्वप्रयोज्यत्वम् इत्युभय सम्बन्धेन गृह्यते तर्हि उभयोः नाम एतावान् सूत्रार्थः कथम् आयाति कर्तुरीप्सिततमं कर्म इति लघुभूतं सूत्रमस्ति किल किन्तु तस्मात् सूत्रात् एतावान् दीर्घभूतः तत्र अर्थः कथम् उपलभ्यते तत् सर्वोऽपि प्रकारः अस्माभिः वक्तुं शक्यते एतावत् बृहत् तत्र लक्षणं कर्मकारकस्य कथम् आयाति प्रकृत धातु पात्र प्रधानी भूत व्यापार आश्रय अभिन्न आश्रय कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्व प्रकारिकाया इच्छा तादृश इच्छोद्देश्यम कारकम सत्कर्म संज्ञम स्यात् फले वैशिष्ट्यं च स्ववाचक धातुवाचकत्व प्रयोज्यत्वं स्ववाचक धातुवाचकत्व स्वप्रयोज्यत्वम् इत्युभय संबंधेन गृह्यते प्रथम संबंधस्य कथम लाभः तदि तत्र प्रथम प्रत्यय महिम्ना लभ्यते द्वितीय संबंधश्च कर्तृमहिम्ना लभ्यते लक्षण समन्वयश्च एवं कर्तुं शक्यते देवदत्तः तण्डुलं पचति इत्यत्र प्रकृत धातु पात्र प्रधानी भूत व्यापार आश्रय भिन्न आश्रय कर्ता देवदत्तः भवति देवदत्त वृत्ति व्यापार फूत्कारादि रूप व्यापारः भवति तादृश व्यापार प्रयोज्यं फलं विक्लिप्तिर्भवति तदाश्रयः तण्डुलः भवति तदाश्रयत्व प्रकारिका इच्छा तण्डुलः विक्लिप्त्याश्रयो जायताम् इत्याकारिका इच्छा भवति तादृश इच्छोद्देश्यं तण्डुलः एव भवति अतः तण्डुलस्य पचधात्कर्तृक्रियाजनकत्वात् कारकं सत्कर्म संज्ञा जायते इति एवमेव करणकारकं स्वनिष्ठ व्यापार अव्यवधानेन फल निष्पादकत्वं करणत्वं बाणेन हन्ति इत्यत्र स्वं नाम लक्षण समन्वयः स्वं नाम बाणः तन्निष्ठा व्यापारः प्राण वियोगानुकूल व्यापारः तादृश बाण निष्ठ व्यापार अव्यवहितोत्तर बाली वृत्ति प्राण वियोगः अस्ति एवं च तत्र बाणस्य कर्तृत्वं बाणस्य करणत्वम् अस्ति एवमेव अग्रे सर्वत्रापि समन्वयः कर्तुं शक्यते एतावदेव भवतु क्रमेण नाम बहु किमपि मनसि अस्ति वक्तुम् इदानीं मनसि सन्तोषः नास्ति यतोहि किम् उत्पुलत्य अस्माभिः व्याख्यानं कृतमस्ति अस्माकं परम्परायां तु क्रमेण एकैकं पदं गृहीत्वा व्याख्यानं भवति किन्तु अत्र एवमेव व्याख्यानं कर्तुं शक्यते अन्या गतिर्नास्ति इति तर्हि इत्युक्त्वा अहमत्र विरमामि संशयाः सन्ति चेत् प्रष्टुमर्हन्ति किन्तु अहं किञ्चित् अत्र मोबाइल द्वारा एव श्रोतुं शक्नोमि लैपटॉप मध्ये काचित् समस्या जाता अस्ति अहं वदामि चेत् भवन्तः श्रोतुं पारयन्ति किन्तु यदा भवन्तः किञ्चित् अत्र वदन्ति चेत् अहम् अत्र श्रोतुं न शक्नोमि न जाने किं जातमस्ति